श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं। श्रीदेव्य उवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनीं दरिद्रदलनोपाय मञ्जसैव धनप्रदं। श्रीशिव उवाच पूजयन् पार्वतीवाक्यमिदमाह महेश्वरः उचितं जगदम्बासि भूतानुकम्पया ससीतं सानुजं राम साञ्जसेयं सहानुगं प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमं धनदं श्रद्धानानं सद्यः सुलभकारकं योगक्षेमकरं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदासु नाशमेति दरिद्रता भूभवां स भवां भूत्यै भक्तिकल्पलतां शुभं प्रार्थयेत्तां यथा कामं कामधेनुस्वरूपिणीं धनदे देवी दानशीले दयाकरी त्वं प्रसीद महेशानि यथार्थं प्रार्थयाम्यहम्। धरामारप्रिये पुण्ये दस्ये धनपूजिते सुधनं धार्मिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये सिखी सखमनोमूर्ते प्रसीद प्रणतिमयी आरक्तचरणाम्भोजे सिद्धिसर्वार्धदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकच मूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकसैर्दिव्यै भक्तचिन्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजसे कणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्मधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनं मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधारूपे वसुवासववन्दिते धनदेयजमानाय वरदे वरदा भव ब्रह्मण्यैर्ब्राह्मणैः पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधि शयनं सुधनप्रदं श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वती स प्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्ष्यं धनलाभो भवेत् ध्रुवं धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु तत्प्रसादास्मे धनधान्यादिसम्पदः इति श्री धनलक्ष्मी स्तोत्रं सम्पूर्णम्।